येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि निश्चयम्। अमित्रयं नमस्कृत्य वैयाकरणसिद्धान्तकौमुदीयं अस्माकं स्वाङ्गाच्च उपसर्गात् असंयोगोपधात् इति सूत्रं प्रचलति। तत्र स्वाङ्ग इति शब्दः आगतः अस्ति। स्वाङ्गं स्वाङ्गाच्च उपसर्जनात् असंयोगोपधात् सूत्रविवरणं तस्य उदाहरणम् इत्यादिकं समाप्तं। दलप्रयोजनमपि प्रतिपादितं। तत्र अहम् एतत् पदमस्ति स्वाङ्गम् इति पदमस्ति। तर्हि स्वाङ्गम् इत्यस्य अस्मिन् प्रकरणे स्वाङ्गम् इत्यस्य कः अर्थः भवति अथवा किं किं स्वाङ्गम् इत्युच्यते इति विषयः चर्चितः अस्ति। तस्य अस्माभिः तस्य विचारः आरब्धः। स्वाङ्गं प्राणिस्थम् अविकारचम् अतस्थं तत्र दृष्टं च तेन चेत् तत्तथायुतम् इति तत्र स्वाङ्गलक्षणानि त्रीणि उक्तानि सन्ति। तत्र अद्रवं मूर्तिमत् स्वाङ्गं प्राणिस्थम् अविकारजम् इति विषये अस्माभिः चर्चा कृता ह्यः। अद्रवं यद्द्रवं न भवति, मूर्तिमत् स्यात्, प्राणिस्थं स्यात्, प्राणिनि वर्तमानं स्यात्, अविकारजं स्यात्, विकारात् उत्पन्नं न स्यात् इत्यादि लक्षणानि प्रथमम् उक्तानि। तस्य अद्रवम् तस्य प्रत्युदाहरणानि अपि सन्ति। द्रवेतरं द्रवं भवति चेत् तद् किं न भवति, स्वाङ्गं नास्ति। यदा इति प्रत्युदाहरणं तत्र द्रवमस्ति, तेन कारणेन स्वाङ्गं नास्ति। स्वाङ्गं नास्ति इति कृत्वा ततः ङीष् न भवति। एवमेवं मूर्तिमत् इति भवति। मूर्ति द्रव्यत्वं स्यात्, मूर्तिमान् स्यात्। यदि मूर्ति नास्ति, द्रव्यम् इति रूपेण नास्ति, एवं तत्रापि न भवति। यदा सुज्ञाना इति ज्ञानं नाम मूर्तिमत् नास्ति। प्राणिस्थं प्राणिषु वर्तमानं, तत्र सुमुखा शाला, अत्र तु प्राणी नास्ति, प्राणिषु वर्तमानं नास्ति। अनन्तरम् अप्राणिस्थत्वात् इति प्रत्युदाहरणं। तत्र पुनः विकारजत्वात् इत्यस्य सुशोभा इति उक्तं। तत्र विकारजत्वात् तत्र स्वेल्लिङ्ग् इति अस्ति। तत्र तत्तु विकारजन्यम् अस्ति। रोगेण विकारजन्यं स्यात्, तेन कारणेन तत्रापि अयं विषयः नास्ति इति एतावदेकं प्रथमं लक्षणं तत्र अस्माभिः ह्यः चर्चितम्। इदानीम् अस्माभिः द्वितीयं लक्षणं चर्चनीयमस्ति। द्वितीयं लक्षणं च इति अस्ति द्वितीयं लक्षणं। तत्र वयं पश्यामः अतः अतस्थं तत्र दृष्टं च इति अस्ति। तत्र तस्य विवरणं पश्यामः। तद् सद्य प्राणिनि न तिष्ठति, परन्तु शरीरावयवः, यदा केशः नखः इत्यादि अवयवाः भवन्ति, तदपि शरीरस्य भागः एव, परन्तु तत्तु शरीरे नास्ति। तदेव अतस्थम् इति।
अतस्थम् इति अस्ति। अतस्थम् इत्युक्ते इदानीं सद्य तत्र नास्ति, परन्तु तत्र दृष्टं च, परन्तु पूर्वम् आसीत्, पूर्वम् अस्माभिः दृष्टमस्ति तत्, परन्तु इदानीं नास्ति। यदा उदाहरणं कर्तितः केशः, कर्तितः केशः, केशः कुत्रापि पतितः अस्ति उदाहरणाय। वस्तुतः इदानीं शरीरे नास्ति तत्, परन्तु शरीरे दृष्टं पूर्वं शरीरे दृष्टमासीत्, तत् शरीरे दृष्टम् अस्माभिः। तर्हि तदस्ति अतस्थम्, इदानीं सद्य तत्र नास्ति, तत्र इदानीं नास्ति, न तस्थम् इति। इदानीं तत्र नास्ति, अतस्थम् अप्राणिस्थम् इत्यर्थः। अप्राणिस्थम् इति अतस्थम् इत्यस्य अप्राणिस्थम् इत्यर्थः। परन्तु कथमस्ति, तत्र प्राणिनि दृष्टं यत् तदपि स्वाङ्गम् इत्यर्थः। बालमनोरमां पश्यतु, बालमनोरमां पश्यतु, बालमनोरमायाम् अस्ति विवरणं, पश्यतु। अतस्थं तत्र दृष्टं चेति द्वितीयं स्वाङ्गलक्षणं। तत्र तच्छब्देन प्राणी परामृश्यते। तच्छब्देन तत्र अतस्थम् इत्यत्र तत् इति अस्ति। अतस्थम् इति तत्, तत् इति प्राणी, प्राणी परामृश्यते इत्युक्ते अतस्थम् इत्युक्ते अप्राणिस्थम् इत्यर्थः। तस्थम् इत्युक्ते प्राणिस्थम्, तस्थम् अतस्थम् अप्राणिस्थम्। इदानीं प्राणिनि न वर्तते, परन्तु तत्र प्राणिनि दृष्टं, तत् पूर्वम् अस्माभिः दृष्टं यत् तदपि स्वाङ्गम् इत्यर्थः इति। तदपि स्वाङ्गमस्ति, तस्यापि स्वाङ्गत्वम् अस्ति इति तस्य लक्षणम् इति। अतस्थं तत्र दृष्टं यत् इति तत्र तस्य विवरणम् अस्ति। तर्हि एतद् वयं पश्यामः, तस्य उदाहरणं किं भवति इति वयं पश्यामः। अतस्थं तत्र दृष्टं च, तत्र उक्तं, पश्यन्तु भवन्तः, तत्र लक्षणमस्ति। किं लक्षणमस्ति? प्रत्युदाहरणमस्ति। तत्र प्रत्युदाहरणमस्ति, उदाहरणं तु तत्र एतदस्ति, किं रथ्यास्थानां केशानां, तत्र उदाहरणं दत्तं स्यात् कुत्रचित्। एकक्षणम्, अस्तु, एवमस्ति। रथ्यास्थान रथ्येति इति अस्ति तत्र। रथ्येति, रथ्येति इति सुकेशी सुकेशा वा रथ्या इति उदाहरणं। सुकेशी सुकेशा वा रथ्या उदाहरणमस्ति, एतत् प्रत्युदाहरणं नास्ति, उदाहरणमस्ति। तत्र किमस्ति पश्यतु। सुकेशी इत्यस्य प्रचुराः केशाः यस्यां सा इति अस्ति। प्रचुराः केशाः यस्यां सा इत्यर्थे। रथ्य इत्युक्ते अहं क्यः उक्तवान्, रथ्य इत्युक्ते गली, लघुमार्गः। तत्र लघुमार्गः अस्ति। अहम् एतस्मिन् विषये क्यः उक्तवान्, मार्गस्य केशाः न भवन्ति, मार्गस्य केशाः न भवन्ति। तत्तु कथं भवति, तत्तु कुत्रचित् तत्र केशकर्तनस्य व्यवस्था स्यात्, बार्बर् शॉप वा किमपि ब्यूटी पार्लर वा, ततः केशाः बहिरागताः इति चिन्तयतु। तर्हि तत्र रथ्यायां तत्र अस्ति तत्। तर्हि रथ्यायाः केशाः न, यदा सुकेशी महिला इव सुकेशी रथ्या इति तु न भवति, तत्तु न भवति, परन्तु अत्र केशाः सन्ति मार्गे, केशाः सन्ति मार्गे। तर्हि तत्र लक्षणम् उक्तम् अप्राणिस्थं, तत्र दृष्टं यत्। इदानीं तत् प्राणिनि न वर्तते, केशाः इदानीं मार्गे अस्ति, परन्तु केशाः मार्गे अस्ति चेदपि तत् पूर्वं प्राणिषु दृष्टं, पूर्वं प्राणिषु दृष्टम् अस्माभिः, अर्थात् शरीरावयवरूपेण पूर्वं दृष्टमासीत्, इदानीं नास्ति, इदानीं तु मार्गे अस्ति, कर्तितमस्ति। अस्तु नाम, तदपि स्वाङ्गमित्येव भवति, तस्यापि स्वाङ्गत्वमस्ति। एतत् सर्वं तत्र पारिभाषिकरूपेण उच्यते। तेन कारणेनैव विशेषतया आचार्यः स्वाङ्गलक्षणं प्रतिपादितवान्। अन्यथा स्वाङ्गमित्यत्र एतत् न अन्तर्भवति, तर्हि विशेषलक्षणम् उच्यते अत्र। तर्हि अतस्थं प्राणिस्थ अप्राणिस्थं तत्र
प्राणिनि दृष्टं यत् तदपि स्वाङ्गम्। अत्र पश्यतु, रथ्यायां वर्तमानानां केशानां प्राणिस्थत्व अभावात्, तस्य प्राणिस्थत्वं नास्ति इदानीं, परन्तु पूर्वोक्तलक्षणेन स्वाङ्गत्व असिद्धेः लक्षणान्तरमिति भावः। पूर्वोक्तेन इत्युक्ते तत्र अद्रवं मूर्तिमत् स्वाङ्गं प्राणिस्थम् अविकारजम् इति पूर्वोक्तलक्षणेन अत्र स्वाङ्गत्वसिद्धिः न भवति। स्वाङ्गत्वसिद्धिः न भवति इति कृत्वा लक्षणान्तरमिति भावः। अत्र लक्षणान्तरम् उक्तं, तेन अपरं लक्षणम् उक्तं, द्वितीयं लक्षणं तेन कारणेन उक्तम् इत्यर्थः। प्रथमलक्षणे एतत् न अन्तर्भवति, प्रथमलक्षणे एतत् न अन्तर्भवति इति कृत्वा तत्र द्वितीयं लक्षणम् आचार्येण तत्र उक्तम् इति तस्य कथनस्य आशयः। इति तस्य अर्थात् स्वाङ्गस्य द्वितीयं लक्षणम् एतदस्ति। स्वाङ्गस्य प्रथमं लक्षणं, स्वाङ्गं नाम तत्र प्रथमं लक्षणमस्ति अद्रवं मूर्तिमत् स्वाङ्गं प्राणिस्थम् अविकारजम् इति प्रथमं लक्षणं। द्वितीयं लक्षणम् अतस्थं तत्र दृष्टं च इति द्वितीयं लक्षणं। तर्हि तत्र उदाहरणमुक्ति सुकेशी सुकेशा इति। यदा अत्र अस्ति, भवन्तः द्रष्टुं शक्नुमः, अप्राणिस्थस्यापि प्राणिनि दृष्टत्वात् इति अस्माभिः तस्य लक्षणम् इदानीं चर्चितम्। अर्थात् तत् प्राणिस्थं नास्ति, तथापि पूर्वं प्राणिनि दृष्टत्वात् इदानीमपि तस्य स्वाङ्गत्वम् अस्ति। इदानीं तृतीयमस्ति तेन चेत् तथायुतम् इति तृतीयं लक्षणं। तेन चेत् तथायुतम् इति अस्ति। तेन चेत् तथायुतम् इति तत्र लक्षणम् अस्ति। तेन चेत् तथायुतम् इति, तेन चेत् तत् तथायुतम् इति अस्ति। तत्र एकं तत् अपि अस्ति। तेन पदच्छेदः तेन चेत् तत् तथा युतम् इति अस्ति। तेन चेत् तत् तथा युतम् इति तत्र पदच्छेदः भवति। तेन चेत् तत् तथा युतम्, चेत् यदि इति, तेन प्राणिस्थ इति पश्यतु। तत्र यदि तेन इत्युक्ते प्राणिस्थ, प्राणिषु वर्तमानादि अवयवाः इति यदा वयं जानीमः, तत्र यदा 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 एक आपणं, वस्त्रस्य आपणः, वस्त्रापणस्य पुरतः तत्र पुरुषाणां महिलानां सर्वं मूर्तयः भवन्ति, तत्र वस्त्रधारणम् इत्यादिकं कृत्वा स्थापयन्ति। तर्हि मनुष्ये दृष्टाः स्तनादयः अवयवाः मूर्तिषु अपि दृश्यते। तत्सर्वं यदा यदा मानवः अस्ति तदा तत्रापि दृश्यते। पुरुषाः चेत् पुरुषावयवाः भवन्ति, महिला चेत् महिलावयवाः भवन्ति। तत्सर्वं यथा अस्ति तथैव दृश्यते। तर्हि पश्यतु, यदि तेन प्राणिस्थ स्तनादि आकृतिना तत्र यदि भवति, तद् तादृश अवयवाः, तादृशयुक्ताः अवयवाः अप्राणिषु दृश्यते। अर्थात् इदानीं तत् प्राणी नास्ति, मूर्ति वा प्रतिमा वा तादृशमस्ति, अप्राणी अस्ति, तत्र दृष्टं भवति अथवा तत्र युक्तं भवति, युतमस्ति, सम्बद्धमस्ति। युतं नाम सम्बद्धम् इत्यर्थः। युतं नाम सम्बद्धम् इति तस्य अर्थः। यदि युतं भवति तदा तत् अङ्गम् इति। तर्हि अन्वयक्रमः एवं भवति, चेत् इत्यस्य यदि, तेन तत् तथा युतं तत् तदा अङ्गम् इति अस्ति। तदा अन्वयः करणीयः। कथमस्ति? यदि चेत् इति प्रथमं स्वीकरणीयं। चेत् इत्युक्ते यदि इत्यर्थे तत्र यदि तेन इति अत्र कदाचित् स्यात् मनोरमायां पश्यामः। तृतीयम् अत्र भाष्ये स्वाङ्गम् अप्राणिनोपि चेदिति यद्यर्थे तेन पश्यतु, प्राणिस्थेन स्तनाद्य अङ्गाकृतिक अवयवविशेषेण तद् अप्राणिद्रव्यं प्रतिमादि तथा प्राणिद्रव्यवद्युतं सम्बद्धं यदि तदा तत् स्तनाकृतिकम् अप्राणिनोपि स्वाङ्गम् इत्यर्थः। पश्यतु,
एतत् स्पष्टम् उक्तमस्ति। अत्र किमस्ति प्राणि तत्र अस्ति यदि तेन प्राणिस्थेन स्तनाद्य अङ्गाकृतिक अवयवविशेषेण अर्थात् अवयवविशेषस्य आकृतिः अस्ति तत् अप्राणिद्रव्यम् अर्थात् प्रतिमादि तथा प्राणिद्रव्यवत् युतं प्राणिद्रव्ये यदा भवति तदा युतं भवति सम्बद्धं भवति यदि तदा तद् स्तनाद्याकृतिकम् अप्राणिनोऽपि स्वाङ्गमित्यर्थः तद् तस्य अवयवमित्येव अर्थः भवति स्वाङ्गमित्येव तस्य अर्थः भवति स्वाङ्गमित्येव तस्य लक्षणं स्वीकरणीयम् इति अवयवरूपेणैव तत् स्वीकरणीयम् इत्यर्थः मूर्त्यादिषु ये अवयवाः भवन्ति ते अपि स्वाङ्गमित्येव उच्यते तेन कारणेन तत्र एवम् उदाहरणमस्ति सुस्तनी सुस्तना वा प्रतिमा इति अस्ति सुस्तनी सुस्तना वा प्रतिमा इति अस्ति शोभनौ स्तनौ स्तनौ इत्युक्ते स्तन आकृति इत्यर्थः तत्र वस्तुतः मूर्तिः अस्ति शोभनौ स्तनौ स्तनाकृति अवयवौ यस्याः इति विग्रहः इत्युक्ते तत्र प्रतिमागतयोः स्तनाकृतिकावयवयोः कदाचिदपि प्राणिस्तत्वाभावात् प्राण्यन्तरे अदृष्टत्वात् पूर्वलक्षणद्वयस्यापि अप्रवृत्तेः लक्षणान्तरमिदम् इति एतत् तृतीयं लक्षणं किमर्थं तृतीयं लक्षणम् आरब्धम् इत्यर्थे प्रतिमागतयोः स्तनाकृतिकावयवयोः कदाचिदपि प्राणिस्तत्वाभावात् प्रतिमा अस्ति तत् प्राणी नास्ति कदापि तत् प्राणिषु न प्राण्यन्तरे अदृष्टत्वाच्च पूर्वलक्षणद्वयस्यापि अप्रवृत्तेः इति अप्रवृत्तिः अस्ति पूर्वलक्षणद्वयमपि अत्र न प्रवर्तते इति कृत्वा तत्र किमस्ति लक्षणान्तरमिदं पूर्वोक्तलक्षणद्वयमपि अत्र न प्रवर्तते तेन कारणेन तृतीयं लक्षणम् आरब्धं तेन चेत् तत् तथा युतम् इति तर्हि एतेन प्राणिवत् पश्यतु अत्र प्राणिवत् प्राणसदृशे प्रतिमादिद्रव्ये स्थितत्वात् स्वाङ्गमित्यर्थः इति उक्तं तावत् पर्याप्तमेव तावद् लक्षणं पर्याप्तमस्ति पश्यामः वयं तत्र उदाहरणम् उक्तं प्राणिवत् प्राणिसदृशे स्थितत्वात् इति तस्य उदाहरणम् उक्तं तत्र विवरणं कृतं सुकेशी अथवा सुस्थना सुस्तनी वा प्रतिमा इति प्राणिवत् प्राणिसदृशे स्थितत्वात् इति अस्ति प्राणिवत् प्राणिसदृशे स्थितत्वात् इति तस्य विवरणम् अस्ति एव इति तस्य लक्षणम् उक्त्वा तस्य उदाहरणमपि तत्र प्रतिपादितम् उदाहरणमपि अस्माभिः दृष्टं तर्हि एतावत् इदानीं पश्यतु स्वाङ्गस्य स्त्रीप्रत्ययप्रकरणे यत् स्वाङ्गम् इत्युच्यते तस्य लक्षणत्रयम् उक्तं तद् पुनरपि एकवारं केवलम् अवलोकनं कुर्मः स्वाङ्गम् इत्युक्ते अद्रवं मूर्तिमत् स्वाङ्गं प्राणिस्थम् अविकारजम् इति प्रथमं लक्षणं स्वाङ्गस्य द्वितीयं लक्षणम् अतस्थं तत्र दृष्टं च इति द्वितीयं लक्षणं तदनन्तरं तृतीयं लक्षणं तेन चेत् तथा युतम् इति तृतीयं लक्षणम् इति आहत्य लक्षणत्रयं स्वाङ्गविषये उक्तमस्ति एतावदेव एतस्य सूत्रस्य विवरणमस्ति एतेन सह अत्र एतत् सूत्रस्य विवरणं समाप्तम् एतस्य स्वाङ्गाच्योपसर्जनात् असंयोगोपथात् इति सूत्रविवरणम् अत्र समाप्तम् इदानीं वयम् अग्रे गच्छामः नासिकोदरोष्ठजङ्घादन्तकर्णशृङ्गाच्च इति सूत्रम् किं सूत्रमस्ति नासिका उदर ओष्ठ जङ्घा दन्त कर्ण शृङ्गाद् च इति एतस्य सूत्रस्य विवरणं पदद्वयमस्ति पदद्वयम् अस्ति तत्र एतत् सूत्रमस्ति पश्यामः वयं नासिकोदरौष्ठजङ्घादन्तकर्णशृङ्गाच्च नासिकोदरौष्ठजङ्घादन्तकर्णशृङ्गाच्च के शब्दाः सन्ति इति पश्यामः नासिका नासिक उदर ओष्ठ जङ्घा
दंत कर्ण शृंग एतेषां द्वन्द्वसमासः समाहारद्वन्द्वः तत्र पंचमी एकवचनम् एतेभ्यः शब्देभ्यः पंचमी एकवचनं तत्र वा इति अनुवर्तते पूर्वसूत्रात् तत्र ङीष् विधायकं सूत्रं ङीष् इति तत्र अनुवर्तते अन्यतो ङीष् इति सूत्रात् ङीष् इति अनुवर्तते वयं जानीमः एतत् अन्यतो ङीष्तः इति तत्र चलति पूर्वसूत्रात् असंयोगोपधात् इत्यपि अनुवर्तते संयोग उपधायां संयोगवर्णः न स्यात् उपधायाम् इति असंयोगो उपसर्जनादिति तत्र अस्त्येव उपसर्जनादिति तत्र पूर्वमपि आसीत् उपसर्जनादिति उक्तमासीत् कारणं तत्र इतपर्यन्तम् अनुपसर्जनादिति चलति स्म तर्हि उपसर्जनादिति विशेषमस्ति गतसूत्रेपि वयम् उपसर्जनविषयं पठितवन्तः तत्र अनन्तरं पुनः च एतत् सर्वं यथा पूर्वम् अनुवर्ति भवति रैट् अत्र एवमस्ति अत्रापि ङीष् प्रत्ययस्य विकल्पेन विधिः अस्मिन् सूत्रे विकल्पविधिः अस्ति ङीष् प्रत्ययः विकल्पेन विधीयते केभ्यः विधीयते एतेभ्यः शब्देभ्यः नासिका उदर ओष्ठ जङ्घा दन्त कर्ण शृङ्गात् इति स्वाङ्गविषयः अत्रापि अस्ति तत्र स्वाङ्गात् उपसर्जनात् इत्येव तत्र एतस्य सूत्रस्य आवश्यकता का इत्युक्ते इदानीम् अग्रे अग्रिमं सूत्रमस्ति यत्र इदानीम् न क्रोणादि बहुवचः इति एकं सूत्रमस्ति न क्रोणादि बहुवचः इति अग्रे एकं सूत्रमस्ति क्रोणादेः बहुवचश्च अर्थात् एकाधिक स्वरवर्णाः यत्र भवन्ति बहुवच् बहु अच् भवति तत्र यदा बहुवच् विषयः यत्र भवति बहवः अचः यस्य सः इति बहुवच् तत्र ङीष् निषेधः अस्ति तदग्रे वयं पठामः नेक्स्ट सूत्रमस्ति न क्रोडादि बहुवचः इति सूत्रमस्ति क्रोडादेः बहुवचश्च स्वाङ्गात् न ङीष् इति तत्र पूर्णरूपेण प्रतिषेधः अस्ति तस्य प्रतिषेधस्य अपवादरूपेण इदं सूत्रमस्ति नासिका उदराष्ट जङ्घा दन्त कर्ण शृङ्गाच्च इति सूत्रमस्ति तत्र तस्य प्रतिषेधः अस्ति कस्य प्रतिषेधः पूर्वसूत्रस्य प्रतिषेधः अस्ति अत्र अर्थात् अत्र किञ्चित् विषयद्वयमस्ति यदा अहं तत्र विवरणं करिष्यामि तत्र तदेव तत्र उक्तं बहुवचनलक्षणे संयोगोपदलक्षणे च प्रतिषेधे प्राप्तं वचनं तत्र उभयदापि प्रतिषेधः अस्ति यदा असंयोगोपधा इति अस्ति असंयोगोपधा इति अस्ति तस्यापि प्रतिषेधः अत्र संयोग तत्र पश्यतु असंयोगोपधा इति संयोगोपदलक्षणे प्रतिषेधः अस्ति यत्र उपधायां संयोगः भवति तत्रापि ङीष् प्रतिषेधः अस्ति कारणं वयं पूर्वसूत्रे पठितवन्तः स्वाङ्गाच्च असंयोगोपधात् इति सूत्रं पठितवन्तः असंयोगोपधा भवेत् इति अस्ति तर्हि उभयत्रापि बहुवचनलक्षणे संयोगोपदलक्षणे च प्रतिषेधे प्राप्ते वचनम् इत्युक्ते यत्र बहुवच् निमित्तं भवति तत्र ङीष् प्रत्ययस्य प्रतिषेधः अस्ति पूर्वसूत्र अग्रिमसूत्रेण संयोगोपदलक्षणस्यापि यत्र संयोग उपधायां संयोगः भवति तत्रापि निषेधः अस्ति पूर्वसूत्रेण वयं पठितवन्तः तर्हि तादृश प्रतिषेधे प्राप्ते इदं वचनम् इति अस्ति इदं वचनम् इति अस्ति तत्र तेन तत्र एकैकं पश्यामः तत्र किञ्चित् विवरणमस्ति सूत्रे पञ्चशब्दाः सन्ति नासिका पञ्चशब्दाः सन्ति नासिका उदर ओष्ठ जङ्घा दन्त कर्ण शृङ्ग सप्तवर्ण तत्र सन्ति तत्र नासिका अनन्तरम् उदर इति शब्दौ एतौ शब्दौ तत्र एवमस्ति न क्रोणादि बहुवचः इति सूत्रेण न क्रोणादि बहुवचः इति सूत्रेण तत्र बहुवच् अस्ति इत्युक्ते द्वा अपेक्षया अधिकं तत्र नासिक इति शब्दे त्रयः
अचक्ति क उदर इत्यत्रापि त्रयः स्वराः सन्ति तर्हि बहुवच् अस्ति इति कृत्वा तत्र किं न भवति अग्रिमसूत्रेण तत्र नीष् प्रतिषेधः अस्ति तस्य अपवादरूपेण इदं सूत्रं तस्य अपवादरूपेण अर्थात् न क्रोडादि बहुवचः इति सूत्रेण यत्र बहुवच लक्षणमस्ति तत्र नीष् प्रतिषेधः उक्तः परन्तु अत्र नासिकशब्दस्य अनन्तरम् उदरशब्दस्य प्रयोगे तत्र तथा नास्ति तत्र किमस्ति तत्र नीष् भवति इति अस्ति तेन कारणेन आचार्यः इदं सूत्रम् अत्र उक्त्वा तस्य अपवादत्वं प्रतिपादयति पश्यतु इदम् अपवादसूत्रम् एक पूर्वसूत्रमस्ति तस्य अपवादः अनन्तरम् एकम् उत्तरसूत्रमस्ति तस्यापि अपवादः अत्र शास्त्रस्य किञ्चित् एवम् अस्ति विशेषः अस्ति तत्र किमस्ति पश्यतु तत्र एक परिभाषा अस्ति अहं तद्वदामि अहम् अनन्तरं मध्ये अपवादाः पूर्वान् विधीन् बाधन्ते न उत्तरान् इति अस्ति तर्हि तत्र एव नियमः अस्ति तत्र पूर्वम् अपि तस्यापि तत्र अपवादः अस्ति स्वाङ्गाच्च संयोगोपधात् इति सूत्रस्यापि अपवादसूत्रमेतत् न क्रोडादि बहुवचः इति सूत्रस्यापि अपवादसूत्रं भवन्तः पश्यन्तु सूत्रसङ्ख्यां पश्यतु अत्र 55 अस्ति 4155 अस्ति एतत् पूर्वतनं सूत्रं पश्यतु 4154 तस्य अपवादः अस्ति अत्र असंयोगोपधा इति अस्ति अत्र सूत्रे संयोगोपधा तस्य पश्यतु अत्र संयोगोपधा अस्ति तत्र ओष्ठशब्दः अस्ति जङ्घाशब्दः अस्ति दन्तशब्दः अस्ति शृङ्गशब्दः एते सर्वे शब्दाः संयोगोपधा अस्ति एते सर्वे शब्दाः संयोगोपधा अस्ति तर्हि संयोगोपधा अस्ति उपधायां पश्यतु घा न्त ष्ठ इति सर्वं संयोगोपधा अस्ति उपधायां संयोगः अस्ति तर्हि तस्य अपवादरूपेण अर्थात् पूर्वसूत्रस्य अपवादः अस्ति एतत् सूत्रम् अनन्तरम् अग्रे वयं पश्यामः न क्रोडादि बहुवचः अत्र यत्र यत्र ये बहु अचः यत्र बहवः अचः यत्र भवन्ति इति यस्य सः इति भवति तर्हि अत्रापि एतस्यापि अपवादः अस्ति अत्र पश्यतु अत्र नासिका उदर इत्यादि शब्दः बहुवचः भवति इति कृत्वा तस्यापि अपवादः तर्हि इदं सूत्रं पूर्वसूत्रस्यापि अपवादः अस्ति उत्तरसूत्रस्यापि अपवादः अस्ति तत्र एवम् अस्ति तद् एतद् भवता ज्ञातव्यमस्ति इति कृत्वा तदेव इदानीं सिद्धान्तकौमुदीं वयं पश्यामः एभ्यः वा ङीष् स्यात् एभ्यः इत्युक्ते एतेभ्यः शब्देभ्यः इत्यर्थः एतेभ्यः शब्देभ्यः इति सूत्रार्थं तु वयम् इतः पश्यामः भवन्तः पश्यन्तु पत्र पश्यतु न यदा पश्यतु प्रथमं नासिका आद्यन्ताद् नासिकाद्यन्ताद् इति नासिका उदर ओष्ठ जङ्घा दन्त कर्ण शृङ्गाच्च इति अत्र मुद्रणे काचित् समस्या अस्ति एव नासिकाद्यन्ताद् प्रातिपदिकात् स्त्रियां ङीष् प्रत्ययः भवति इति सूत्रार्थः इति तत्र सूत्रार्थः भवति उपसर्जनीभूत नासिकादिशब्दान्तेभ्यः इत्यर्थः उपसर्जनीभूत नासिकादिशब्देभ्यः नासिकादिशब्दान्तेभ्यः इत्यर्थः अर्थात् पूर्वसूत्रात् वयं सर्वम् अनुवृत्तिं कृतवन्तः तेन तत्र समस्या नास्ति तर्हि तदेव इदानीं वयं सिद्धान्तकौमुदीं प्रति किञ्चित् गच्छामः पश्यतु येभ्यः ङीष् स्यात् उक्तं मया आद्ययोः बहुवच लक्षणः निषेधः बाध्यते पश्यतु आद्ययोः इत्युक्ते नासिका शब्दः अनन्तरं कः शब्दः उदरशब्दः नासिका अनन्तरम् उदरः इति शब्दद्वयोः कीदृशप्रतिषेधं बाधते बहुवच लक्षणो निषेधो बाध्यते इत्युक्ते अग्रिमसूत्रेण यद् ङीष् निषेधः अस्ति तं निषेधं बाधित्वा अत्र ङीष् भवति इत्यर्थः ङीष् भवति विकल्पेन ङीष् भवति पूर्ण नित्यं न विकल्पेन ङीष् भवति तत्र एवमस्ति तत्र कथं भवति तद्
पुरस्ताद अपवादाः पुरस्ताद अपवाद न्यायेन इति उक्तम्। पुरस्ताद अपवाद न्यायेन इत्युक्ते सा एका परिभाषा अस्ति। का परिभाषा अस्ति? पुरस्ताद अपवादाः अनन्तरान् विधीन् बाधन्ते न उत्तरान् इति अस्ति। पुरस्ताद अपवादाः अनन्तरान् विधीन् बाधन्ते न उत्तरान् इति अस्ति। अर्थात् एक अपवादसूत्रम् अस्ति, तद् अपवादसूत्रं पूर्वमस्ति, तद् किं करोति? तद् अग्रिमं यदा तत्र पूर्वपठित अपवादशास्त्रं केवलम् अव्यवहित उत्तर अर्थात् केवलं तस्य अनन्तर यद् शास्त्रमस्ति तस्य बाधकं भवति। ततोपि अग्रे यद् भवति तस्य बाधकं न भवति। यदा उदाहरणाय 1 2 3 4 इत्यादि सूत्राणि क्रमशः भवन्ति इति चिन्तयतु। तर्हि 2 इति सूत्रम् अपवादसूत्रम् अस्ति इति चिन्तयतु। 1 2 3 4 2 इति अपवादसूत्रम् अस्ति। अपवादसूत्रम् अस्ति चेत् तेन अपवादसूत्रेण कस्य बाधा भवति? तृतीयस्य बाधा भवति, चतुर्थस्य बाधा न भवति। तदेव अनन्तरान् विधीन् बाधन्ते न उत्तरान् इति तत्र एका परिभाषा अस्ति। एषा परिभाषा अत्र भवन्तः नोट् कृत्वा स्थापयितुं शक्नुवन्ति। तद् कदाचित् अत्र स्यात्, अहं न पश्यामि, एकक्षणम्। अस्तु अस्तु नाम अस्तु, तत्र न दृश्यते। भवन्तः अहं वदामि, यदा भवन्तः परिभाष्यन्तु शेखरमस्ति गृहे तर्हि द्रष्टुं शक्नुवन्ति। किमस्ति? पुरस्तात् अपवादाः अनन्तरान् विधीन् बाधन्ते, पुरस्तात् अपवादाः अनन्तरान् विधीन् बाधन्ते न उत्तरान् इति तत्र नियमः। अर्थात् अनन्तरम् इत्युक्ते अव्यवहित पूर्व अव्यवहित परम् इत्यर्थः। अव्यवहित उत्तरस्य तत्र भवति, न तु अग्रे इति। तत्र न क्रोडादि बहुवचः इत्यस्य अपवादः भवति, ततोपि अग्रे न भवति, तस्य किमर्थम् इति उक्तम् इति अहम् अनन्तरं वदामि। प्रथमम् एतत् जानन्तु भवन्तः। सो पश्यतु, अत्र पुरस्ताद् अपवादाद् न्यायेन किं भवति? तत्र बाधा भवति। कस्य बाधा भवति? क्रोडादि बहुवचः इति सूत्रे यद् बहुवचः इति नियमः अस्ति, निमित्तमस्ति, तस्य अपवादः अस्ति नासिका उदर। कारणं तत्र बहु अच् अस्ति, बहवः अचः तत्र सन्ति। तर्हि तद् अग्रिमसूत्रस्य नियमानुसारम् अत्र निष्प्रतिषेधः भवेत्। परन्तु तस्य अपवादः एषः नियमः नासिका उदर इति बहुवच् प्रातिपदिकानामपि तत्र किं भवति? निष्प्रत्ययः विकल्पेन भवति इति एकः विषयः आगतः। इदानीं पुनः अन्य पञ्चशब्दाः के? ओष्ठ, जङ्घा, दन्त, कर्ण, शृङ्ग इति तत्र पञ्चशब्दाः भवन्ति। तर्हि तेषां पञ्चशब्दानां किं भवति? तत्र पूर्वोक्तस्य अपवादः अस्ति एषः। एतेषां तु कथमस्ति? पूर्वोक्तस्य अपवादः एषः। तत्र किं? स्वाङ्काच्च उपसर्जनाद् असंयोगोपधादिति तत्र पर्युदासः निषेधः, पर्युदासनिषेधः। असंयोगोपधात् इति, असंयोगोपधात् इति तस्य आशयः कः अस्ति? पश्यतु, अत्र यदा वयं तत्र पश्यामः किमस्ति तत्र शब्दः दन्त इति शब्दं स्वीकुर्मः। दन्त इति पश्यतु, दन्त इति शब्दे असंयोगोपधः भवति खलु, संयोगोपधः भवति खलु। तत्र कथमस्ति एतस्य? पश्यतु, द इति। भवन्तः उपधा विषये किञ्चित् भवतां कल्पना सम्यक् भवतु, ये नवीनाः भवन्ति। पश्यतु, द अ इति भवति, न भवति, त भवति, न्त इति करणीयम्, अनन्तरम् अ इति पश्यतु। अत्र उपधां पश्यतु भवन्तः। अकारः अन्तिमवर्णः, अन्तिमवर्णात् पूर्ववर्णः उपधा, उपधास्थानम्। उपधास्थानं नाम कस्यापि प्रातिपदिकस्य अन्तिमवर्णस्य पूर्ववर्णः भवति उपधा इति। तत्र अलोन्त्यात् पूर्व उपधा इति नियमः। अलो अन्त्यात् अलः पूर्वः पूर्व उपधा इति अस्ति। तर्हि वर्णः अ, तस्मात् पूर्ववर्णः अन्त। अत्र पश्यतु, अत्र संयोगः अस्ति। संयोगो नाम किमस्ति? संयोगः नाम हलोनन्तर संयोगः, हलोनन्तर संयोगः इति संयोगसंज्ञा भवति। अत्र यत्र अज्भिरव्यवहितः वर्णौ, अत्र अज्भिरव्यवहितवर्णस्य संयोगः संयोगसंज्ञा भवति इति हलोनन्तर संयोगः।
अत्र अच् मध्ये नास्ति, नकार तकारयोः मध्ये अच् नास्ति इति कृत्वा अयं संयोगः अत्र हलोऽनन्तरं संयोगः इति। पश्यतु तत्र उभधा मध्ये न्त इति अस्ति दन्त, अन्येषां शब्दानामपि एवमेवं भवति। के शब्दाः पश्यतु, अपरवर्णं पश्यतु, तत्र अपरम् उदाहरणं पश्यतु, जङ्घा इति उदाहरणमस्ति। जङ्घा इति उदाहरणेपि एवमेवं भवति। जङ्घा इति ज इति एतद् भवति। अनन्तरं पुनः के वर्णाः भवन्ति अत्र जङ्घा इत्यस्य एकक्षणम् तत्र मम नकारः भवति, अत्र नकारः भवति। पश्यतु जङ्घा इत्यत्र नकारः भवति, तदनन्तरं खकारः भवति, एवं भवति। पश्यतु अत्रापि संयुक्तवर्णः भवति, अनन्तरम् आ भवति। अत्रापि उभधायां संयोगः अस्ति। तर्हि पूर्वसूत्रं भवन्तः स्मरन्तु। पूर्वसूत्रं किमासीत्? स्वाङ्गाच्च उपसर्जनाद् असंयोग उपधात् इति आसीत्। अर्थात् तत्र पर्युदासः इति प्रतिषेधः दत्तः। असंयोगोपधात् न संयोगः उपधायाम् इति तत्र पर्युदासः। तर्हि अत्र उभधायां संयोगः अस्ति, परन्तु यदि असंयोगोपधात् इति कारणेन पूर्णरूपेण प्रतिषेधः आगतः। ङीष् प्रत्ययः अत्र न भवति असंयोगोपधात् इति प्रतिषेधेन। परन्तु एतेषां शब्दानां तत्र आचार्यः वदति एतेभ्यः प्रातिपदिकेभ्यः ङीष् प्रत्ययः विकल्पेन भवति इति वदति। तर्हि तस्य आशयः नाम पूर्वसूत्रस्य अपवादः एषः। पूर्वसूत्रेण यद् असंयोगोपधा इति योजयित्वा आचार्यः संयोगोपधा यत्र भवति तत्र ङीष् प्रतिषेधः उक्तः, तस्य अपवादः एषः इति इदं सूत्रं। तदेव अहम् उक्तवान्, पूर्वसूत्रस्यापि अपवादः भवति, उत्तरसूत्रस्यापि अपवादः भवति इति। तदेव इदानीं पञ्चशब्दानाम् अत्र पूर्वसूत्रस्य अपवादः। तर्हि तत्रापि एवं नियमः अस्ति। तत् कथं भवति इति चेत् तत्र एवं नियमः अस्ति। मध्ये यदि अपवादः भवति, मध्ये अपवादः इत्युक्ते बाध्यशास्त्रद्वयं तस्य मध्ये यद् भवति तद् मध्ये अपवादाः पूर्वान् विधीन् बाधन्ते न उत्तरान् इति तत्रापि कश्चन बाधा भवति इति अस्ति। उत्तरवर्ती विधि तस्य बाधा न भवति इति एका परिभाषा अस्ति। तर्हि एवं तत्र नियमः अस्ति। तर्हि एतेन आधारेण तत्रापि तस्य पूर्वशास्त्रस्यापि तत्र किं भवति? अपवादः भवति। तर्हि एतयोः द्वयोः सूत्रयोः अपवादः अस्ति इदं सूत्रं। तत्र 7 शब्दाः सन्ति। तत्र प्रथमशब्दद्वयम् उत्तरसूत्रस्य अपवादः, अपर 5 शब्दाः 5 प्रातिपदिकानि पूर्वसूत्रस्य अपवादः इति अस्माभिः ज्ञातव्यम्। तर्हि तस्य आधारेण अत्र वयम् अग्रे गन्तुं शक्नुमः। तत्र एवमस्ति, तत्र एवम् ओष्ठादि अत्र पश्यामः, एतद् विवरणं सर्वं तत्र दत्तमस्ति। ओष्ठादीनां पञ्चानाम् इत्युक्ते ओष्ठ जङ्घा दन्त कर्ण शृङ्ग, ओष्ठादीनां पञ्चानाम् असंयोगोपदात् इति पर्युदासे प्राप्ते वचनं नाम सूत्रं मध्ये अपवाद न्यायात् इति। तदपि अहम् उक्तवान्। तत्र एवमस्ति, मध्ये अपवाद न्यायेन इति। अर्थात् तत्र तस्य विवरणं कृतं मया। मध्ये अपवादाः पूर्वान् विधीन् बाधन्ते न उत्तरान्। परिभाषेन्दुशेखरस्य अध्ययनं करणीयम्। कारणं सर्वासामपि परिभाषाणां तत्र अस्मिन् सन्दर्भे विस्तरेण प्रतिपादनम् इति तु न शक्यते। यदि भवन्तः इच्छन्ति तदा अग्रिमे भविष्यकाले वयं पठामः। 200 परिभाषाः सन्ति शास्त्रस्य। किञ्चित् कौतुकमस्ति तत्र, तत् पठनीयः विषयः। अग्रे गच्छामः। सह नञ् लक्षणस्तु प्रतिषेधः
परत्वादस्य बाधकः इति अस्ति। तद् सहनन्यलक्षणस्तु प्रतिषेधः परत्वादस्य बाधकः इति तस्य तत्र इतोपि एकं सूत्रम् अग्रे अस्ति। तत् सूत्रमस्ति सहनञ् विद्यमानपूर्वाच्च इति एकं सूत्रमस्ति। यदा तत् सूत्रं यदा आगच्छति तस्मिन् विषये अहं तस्मिन् सन्दर्भे अहम् एतस्य विवरणं करिष्यामि। कारणं सः नञ् इति इत्यादि पूर्वं यदि भवति एतेभ्यः शब्देभ्यः तर्हि तत्र नीश् न भवति इति प्रतिषेधः अस्ति। नीश् न भवति इति प्रतिषेधः अस्ति। तत्र एतस्य बाधा अपि न भवति। किमर्थम् इत्युक्ते तद् किञ्चित् उत्तरविधिः अस्ति। परत्वादस्य बाधकः तत्र सहनञ् लक्षणस्तु प्रतिषेधः परत्वादस्य बाधकः इति उक्तं। तत्र किमस्ति सहनञ् विद्यमानपूर्वाच्च इति सूत्रं तु इति नासिकोदर सूत्रात् परवर्ती अस्ति। तत्र किमस्ति सः अनन्तरं नञ् तदहं यदा तत्सूत्रम् आगच्छति तस्मिन् सन्दर्भे अहं पुनः अत्र आगत्य विवरणं करिष्यामि। इदानीं वयम् अग्रे गच्छामः। तुङ्गनासिकी तुङ्गनासिका इत्यादि तत्र एकम् उदाहरणम् उक्तं। तुङ्गनासिकी तुङ्गना उन्नता तुंगा नाम उन्नता उन्नता नासिका तुंगा नासिका यस्याः सा तुंगा नासिका यस्याः सा इति विग्रहवाक्यम्। इति तुंगनासिक इति प्रातिपदिकं भवति। किं प्रातिपदिकं भवति? तुंगनासिक इति। तुंगनासिक इति अरे एवं मुद्रणं न करणीयम्। तुंग इति अस्ति खलु तुंग इति एकक्षणम् अहं करिष्यामि। एवं एवं तुंगनासिक इति शब्दः तुंगनासिक इति प्रातिपदिकं। तुंगनासिक इति प्रातिपदिकात् तत्र विकल्पेन ङीप् प्रत्ययः भवति। विकल्पेन ङीप् प्रत्ययः भवति चेत् तुंगनासिक इ इति भवति। तुंगनासिक इ इति भवति चेत् तस्य पुनः यस्य इति च इति अकारलोपः भवति। अकारलोपः भवति चेत् तत्र तुंगनासिक इ इति भवति। तदनन्तरं पुनः तुंगनासिकी इति तत्र तुंगनासिकी इति भवति। एवं प्रातिपदिकं भवति। तुंगनासिकी इति प्रातिपदिकं। तस्मात् सुप्रत्ययस्य लोपे तुंगनासिकी इति एकं रूपं भवति। अपरं रूपम् एतदस्ति यदि टाप् प्रत्ययः भवति तर्हि तुंगनासिका यदि वैकल्पिकम् अस्ति इति टाप् प्रत्ययः भवति। टाप् प्रत्ययः भवति चेदपि तुंगनासिका इति रूपं भवति। तत्र एवं भवति। तस्मात् सुप्रत्यये तस्य लोपे तुंगनासिका इति रूपद्वयं भवति। तर्हि नासिक तुंगनासिकी इत्यपि रूपमस्ति, तुंगनासिका इत्यपि रूपमस्ति। एवम् अन्ये शब्दाः द्रष्टव्याः। तत्र एकम् उदाहरणं तद् दत्तमस्ति। तुंगनासिकी इत्यादि उदाहरणानि। तत्र एतदुक्तं नासिकशब्दः सर्वत्र भवति चेत् सर्वत्र न भवति न इह। किमर्थं? सह नासिका अनासिका इति उदाहरणद्वयं। सह नासिका विद्यमाना नासिका यस्याः सा इति। सह नासिका इति विद्यमाना नासिका यस्याः सा इति सह नासिका। अनन्तरं पुनः द्वितीयमस्ति अविद्यमाना नासिका यस्याः सा इति अनासिका। तत्र सह नञ् विद्यमान इति तदेव अहम् उक्तवान्। इदानीम् अग्रिमसूत्रात् उत्तरसूत्रं तत्र अस्ति। तेन सूत्रेण तत्र किं भवति? अत्र अग्रिमसूत्रमस्ति। न क्रोडादि बहुवचः इति सूत्रम् उत्तरसूत्रं सह नञ् विद्यमानपूर्वाच्च इति सूत्रेण तत्र निषेधः अस्ति। अर्थात् सह पूर्वकनासिका शब्दस्य अनन्तरं तत्र पुनः किमस्ति?
नञ्य नञ्य पूर्व विद्यमान पूर्वस्यापि किं न भवति ङीष् निषेधः अस्ति इति कृत्वा सहनासिका अनासिका इत्यत्र किं न भवति तत्र ङीष् प्रत्ययः न भवति। तदग्रे वयं सहनं विद्यमान पूर्वाच्च इति सूत्रं यदा वयं पठामः तदा इतोपि स्पष्टता भवति। तत्तेन कारणेन अहं तत्र पार्श्वे स्थापयामि। चिन्ता न करणीया। सहनासिका अनासिका तत्र किं न भवति ङीष् प्रत्ययः न भवति, तत्र टाप् एव भवति। तस्य प्रमाणं सूत्रमस्ति अग्रे, तत् पश्यामः अनन्तरम्। अत्र एका काशिकावृत्ति, काशिकावृत्तौ तत्र एकमस्ति। तत्र काशिकावृत्तौ इति एषः वदति, तत्र एकं वाक्यम् अङ्गगात्रकण्ठेभ्यो वक्तव्यम् इति अस्ति। अङ्गगात्रकण्ठेभ्यो वक्तव्यम् इति एकं वाक्यम् अस्ति। इति सिद्धान्तकौमुदीकारस्य मतमस्ति। अत्र द्रष्टव्यं भवति, अत्र वस्तुतः प्रत्यक्षं न दृष्टवान् अहं, परन्तु वृत्ति काशिकावृत्ति मध्ये अस्ति इति तस्य विवरणमस्ति। एनिवे वयम् अग्रे गच्छामः। तत्र एवमस्ति अङ्गशब्दः, कण्ठशब्दः, अनन्तरं गात्रशब्दः। एते त्रयः शब्दाः। एते त्रयः शब्दाः के शब्दाः? अङ्ग, गात्र, कण्ठ इति शब्दत्रयम्। एतानि प्रातिपदिकानि अपि संयोगोपधानि सन्ति। एतानि प्रातिपदिकानि संयोगोपधानि। पश्यतु, अङ्ग, अङ्ग इति शब्दः उपधायां संयोगः अस्ति। गात्र, त र उपधायां संयोगः अस्ति। कण्ठ उपधायां संयोगः अस्ति। तर्हि पूर्वोक्त पञ्चशब्देषु एते न अन्तर्भवन्ति। पूर्वोक्त पञ्चप्रातिपदिकेषु एते न अन्तर्भवन्ति। तस्मात् अयं नियमः एतेषां प्रातिपदिकेभ्यः अपि भवति इति तत्र वृत्ति। अङ्गगात्रकण्ठेभ्यो इति वक्तव्यम् इति, अर्थात् विकल्पेन ङीष् प्रत्ययः भवति इति वक्तव्यम् इति। अङ्गगात्रकण्ठेभ्यः विकल्पेन ङीष् इति तत्र अस्ति। वा ङीष् इति विकल्पेन वा ङीष् इति तदेव तत्र वक्तव्यम् इति वा ङीष् इति अङ्गगात्रकण्ठेभ्यः विकल्पेन ङीष् भवति इति तत्र संयोगोपधत्वात् वचनं। किमर्थम् एतद् विशेषतया? अत्र एतानि प्रातिपदिकानि संयोगोपधानि। तर्हि पूर्व स्वाङ्गाच्च संयोगोपधात् इति सूत्रेण तत्र निषेधः तत्र अस्ति। असंयोगोपध इति अत्र संयोगोपधः अस्ति। तेन कारणेन अत्र किं भवति? अत्रापि ङीष् प्रत्ययः भवतु विकल्पेन इति। तस्मादेव स्वङ्गी स्वङ्गा इति रूपद्वयं तत्र दत्तमस्ति। तत्र उदाहरणमस्ति स्वङ्गी, अर्थात् शोभनानि अङ्गानि यस्याः सा। शोभनानि इति सु अङ्ग, स्वङ्ग इति प्रातिपदिकम्। स्वङ्ग इति प्रातिपदिकात् ङीष् प्रत्ययः विकल्पेन भवति चेत् स्वङ्गी इति एकं रूपम्। अनन्तरं यदि ङीष् प्रत्ययः न भवति, टाप् प्रत्ययः भवति, तर्हि स्वङ्गा इति अपरं रूपम्। एवं यदा तुङ्गनासिकी तुङ्गनासिका इव अत्रापि स्वङ्गी स्वङ्गा इति रूपद्वयं तत्र भवति। ङीष् पक्षे स्वङ्गी, अनन्तरं टाप् पक्षे स्वङ्गा इति एतदस्ति। स्वाङ्गाच असंयोगोपधात् इति तत्र पूर्वसूत्रं, तत्र चकारग्रहणं कृतमस्ति। चकारग्रहणं कृतमस्ति इति कृत्वा तत्र वस्तुतः एतस्य वार्तिकस्य कापि आवश्यकता नास्ति इति केषाञ्चन मतं। तदेव तत्र उच्यते, एतद् च अनुक्तसमुच्चयार्थेन चकारेण संग्राह्यम् इति केचित्। स्वाङ्गाचोपसर्जनात् असंयोगोपधात् इति सूत्रे स्वाङ्गाच इति अस्ति। अत्रापि
स्वाङ्गा च इति अस्माभिः अनुवर्ति कृता अस्ति। तर्हि अत्र चकारग्रहणम् अस्ति। चकारग्रहणेन स्वाङ्गात् च इति चकारग्रहणेन चकारः समुच्चयार्थः। चकारः समुच्चयार्थः। तर्हि तत्र चकारग्रहणेन अनुक्तसमुच्चयः अपि भवति। अर्थात् अत्र केषाञ्चन शब्दानां निर्देशः अस्ति। तत्र ओष्ठ, जङ्घ, दन्त, कर्ण, शृङ्ग इत्यादि शब्दानां तत्र सङ्ग्रहणम् अस्ति। परन्तु चकारग्रहणेन आचार्यः एतदपि उच्यते, तत्र अनुक्तशब्दानामपि तत्र समाहारः भवति। चकारस्य अनुक्त एतदेव पश्यतु, अत्र अनुक्तसमुच्चयार्थेन इति एकः प्रयोगः। चकारस्य समुच्चयार्थः, परन्तु अत्र चकारग्रहणेन अनुक्तानामपि समुच्चयः भवति इति। कुत्रचित् शब्दानाम् इतोपि तत्र योजनं भवितुम् अर्हति इति। एतच्च इत्युक्ते पूर्वोक्तवृत्ति, काशिकावृत्ति वार्तिकं तत्र अनुक्तसमुच्चयार्थेन चकारेण सूत्रे चकारस्य ग्रहणं कृतवन्तः वयं, पूर्वसूत्रात् अनुवृत्तिं कृतवन्तः। तेन चकारेण तत् कीदृशचकारः? अनुक्तसमुच्चयार्थः चकारः। अर्थात् तत्र अनुक्त पूर्वसूत्रे ये शब्दाः, अत्र सूत्रे ये शब्दाः न उक्ताः तेषामपि समुच्चयः भवति इति सङ्ग्राह्यमिति केषाञ्चन आचार्याणां मतम् इति। केषाञ्चन आचार्याणां तत्र एतस्य आवश्यकता नास्ति इति। द्वितीयं तु भाष्याद्य अनुक्तत्वात् अप्रमाणम् इति प्रामाणिकाः। वस्तुतः एतद् वार्तिकं भाष्ये नास्ति। भाष्ये नास्ति, भाष्ये नास्ति, भाष्ये अनुक्तमस्ति। भाष्ये अनुक्तमस्ति इति कृत्वा, भाष्ये अनुक्तमस्ति इति कृत्वा एतस्य वार्तिकस्य प्रामाणिकता नास्ति इति प्रामाणिकाः वदन्ति। ये वैयाकरणाः, प्रामाणिकाः वैयाकरणाः एतद् वदन्ति। एतस्य वस्तुतः प्रामाणिकत्वं नास्ति इति तस्य आशयः। एतत् किम् अङ्गगात्रकण्ठेभ्यो वक्तव्यम् इति वार्तिकस्य प्रामाणिकता नास्ति। किमर्थं प्रामाणिकता नास्ति? एतत् महाभाष्ये नास्ति। भाष्यादि अनुक्तत्वात् इति उक्तं। तत्र अनुक्तमस्ति, तेन कारणेन एतस्य तत्र एतत् नास्ति इति। एतावत् उक्त्वा वयम् एतस्मिन् सूत्रे कानिचन वार्तिकानि सन्ति। तेषां वार्तिकानि एकवारं वयं पश्यामः। द्वित्रिवार्तिकानि सन्ति। अत्र प्रथमं वार्तिकं पुच्छाच्च। पुच्छ इति शब्दः, पुच्छ इति शब्दः संयोगोपधः। पुच्छ इति शब्दः संयोगोपधः अस्ति। तेन तत्र असंयोगोपधात् इति पर्युदासप्रतिषेधः अस्ति पुच्छशब्दस्य। परन्तु अत्र विशेषतया उच्यते किमस्ति? पुच्छशब्दात् किं भवति? विकल्पेन ङीष् भवति इति। संयोगोपधत्वे अपि पुच्छशब्दान्तात् ङीष् वा वक्तव्यम् इत्यर्थः। संयोगोपधत्वम् अस्ति पुच्छशब्दस्य, छ इति अस्ति। तर्हि संयोगोपधत्वम् अस्ति चेदपि पुच्छशब्दान्तात् ङीष् वा वक्तव्यम् इति तस्य वार्तिकस्य अर्थः। उदाहरणं सुपुच्छी सुपुच्छा इति अस्ति। सुपुच्छी सुपुच्छा इति अस्ति। तत्रापि एवमस्ति। शोभनं पुच्छं, शोभनं पुच्छं यस्याः सा, शोभनं पुच्छं यस्याः सा इत्यर्थे सुपुच्छ इति प्रातिपदिकं। सुपुच्छ इति वदति। सुपुच्छ इति प्रातिपदिकं भवति। शोभनं पुच्छं यस्याः सा इति तत्र पदार्थः। तत्र विकल्पेन ङीष् प्रत्ययः भवति। तर्हि सुपुच्छ शब्देन अनेन वार्तिकेन विकल्पेन ङीष् प्रत्ययः भवति।
तत्र यस्य इति च इति अकारलोपादिकं कृत्वा तत्र किं भवति सुपुच्छी इति प्रातिपदिकं भवति तत्र सुपुच्छी इति प्रातिपदिकं भवति भवन्तः जान प्रक्रिया इदानीं यस्य इति च इति अकारलोपः करणीयः सुपुच्छी इति तत्र प्रातिपदिकं सुपुच्छी इति प्रातिपदिकात् सुप्रत्ययस्य लोपे किं भवति सुबुद्धि इति प्रथम एकवचनं भवति इति एकं रूपम् अपरन्तु यदि अप्रत्ययः भवति टापु भवति चेत् तत्र एवं भवति आ इति भवति आ भवति चेत् तत्र सुबुच्छा इति रूपं भवति एवं रूपद्वयं यदा पूर्वप्रकारेण तत्र सुबुच्छा इति तत्र सुप्रत्यये तस्य एवं सुबुच्छा इति रूपद्वयं तदेव इदं वार्तिकं किमस्ति पुच्छाच्छ इति वार्तिकमस्ति विशेषतया किमपि वक्तव्यं रूपद्वयं भवति इति अपरं वार्तिकमस्ति इतोपि एकं वार्तिकमस्ति पश्य वार्तिकद्वयं त्रयम् अस्ति एवमस्ति कबरमणि विशेषरेभ्यो नित्यम् इति अस्ति तत्र नित्यं निष्कृतीयते वार्तिकेन केभ्यः शब्देभ्यः कबर मणि विष शर एतेभ्यः शब्देभ्यः नित्यं निष्प्रत्ययः भवति नित्यं निष्प्रत्ययः भवति के शब्दाः कबर शब्दः नाम चित्रवर्णं दर्शयति कबरवर्णः वर्णविशेषः तदनन्तरं मणि तदनन्तरं विष तदनन्तरं शर एतेभ्यः शब्देभ्यः नित्यं एतेभ्यः शब्देभ्यः नित्यं तत्र किं भवति कबरादिभ्यः परः यः पुच्छशब्दः तदन्ताद् नित्यं ङीष् इति वक्तव्यम् इति भवति अर्थात् केवलं कबरपुच्छं मणिपुच्छम् इत्यादि इत्यादि भवति तर्हि एते पूर्वशब्दाः भवन्ति कबरादिशब्दः पूर्वशब्दाः तस्य परं पुच्छशब्दः भवति तदन्ताद् नित्यं ङीष् इत्यर्थः कबर मणि यदा विषपुच्छम् इत्यादिकं भवति खलु विषपुच्छा इति भवति यदा तत्र वृश्चिकः अस्ति विषपुच्छं भवति तस्य तर्हि कबरपुच्छं चित्रवर्णस्य युक्तं मयूरी भवति मयूरी कथं भवति तत्र मयूरी तस्याः मयूरः मयूरी इति तत्र भवति मणिपुच्छं विषपुच्छं शरपुच्छम् इत्यादि प्रयोगाः भवन्ति तत्र विकल्पत्वं वैकल्पिकं नास्ति तत्र ङीष् नित्यं भवति इत्यर्थः इति तस्य वार्तिकस्य आशयः तत्र एवं वार्तिकार्थः अत्र दत्तः अस्ति भवन्तः द्रष्टुं शक्नुवन्ति कबरादिभ्यः परः यः पुच्छशब्दः तदन्ताद् नित्यं ङीष् वक्तव्यम् इति पुच्छाच्छ इत्युक्त विकल्प अपवादः इति पुच्छाच्छ इति पूर्वम् उक्तमासीत् तस्य विकल्पस्य अपवादः अस्ति एषः तत्र कबरमित्यस्य व्याख्यानं चित्रम् इति कबर शब्दस्य अर्थः अस्ति चित्रम् इति तदेव अत्र दत्तं कबरं चित्रं पुच्छं यस्याः सा कबरपुच्छी तत्र मयूरी इत्यादि तत्र कबरपुच्छी इत्यस्य विग्रहवाक्यं तत्र दत्तमस्ति कबरं नाम तस्य व्याख्यानम् अस्ति चित्रं कबरम् इत्युक्ते चित्रवर्णः कबरं पुच्छं यस्याः सा इति कबरपुच्छी इति तत्र अस्ति मयूरी इत्यादि इति तत्र प्रक्रिया न द्रष्टव्या अस्ति तत्र नित्यमस्ति कबरपुच्छ इ कबरपुच्छी इति भवति तत्र इतोपि उपमानात् पक्षाच्च पुच्छाच्च इति तत्रापि नित्यमित्येव उपमानात् पक्षात् च पुच्छात् च इति अस्ति तस्य आशयः कः उपमानशब्दः यदि पूर्वं भवति उपमानात् परौ यौ पक्षपुच्छ शब्दौ तदन्तादपि ङीष् इति भवति नित्यमस्ति किमस्ति उपमानशब्दः पूर्वं भवति उपमानरूपेण भवति उपमानात् परौ यौ पक्षशब्दः पुच्छशब्दः यदि शब्दद्वयं यदि भवति तर्हि तत्र किं भवति तत्रापि ङीष् भवति नित्यमित्येवेति नित्यम् इति भवति नित्यं ङीष् भवति अतः उदाहरणं पश्यतु उलूकपक्षी शाला उलूकः नाम पक्षिविशेषः औल् तदा उलूकः उलूकपक्षी शालायाः विशेषः
उलूकः पक्षिविशेषः। उलूकपक्षौ इव पक्षौ पार्श्वे यस्याः शालायाः सा उलूकपक्षीशाला। उलूकपक्षी तस्य पंखः भवति, पक्षः भवति, तस्य पक्ष इव पार्श्वभागः कस्यापि शालायाः। तर्हि तद् उपमानमस्ति, शालायाः उपमानमस्ति तत्। तस्मात् तत्र उलूकपक्षी इति उलूकपक्ष इति उपमानमस्ति। उपमानं शालायाः उपमानं करोति। उलूकपक्षीशाला इति तत्र उलूकपक्ष शब्दात् तत्र किं भवति, उपमानात् तत्र पक्षशब्दः अस्ति खलु, तत्र पक्षशब्दः अस्ति, तेन कारणेन पक्षशब्दः उलूक इति उपमानमस्ति। उलूक इति उपमानं, तस्मात् पक्षशब्दः, तस्मात् पुनः किं भवति, तत्र उलूक इति उपमानशब्दात् पक्षशब्दः आगतः इति नित्यं तत्र निष्पत्ति उलूक पक्षी इति भवति। एवमेवं उलूकपुच्छी सेना, उलूकपुच्छी सेना इत्यपि उदाहरणद्वयं तत्र दत्तमस्ति। उलूकपुच्छी सेना इति अस्ति। उलूकपुच्छी सेना इत्युक्ते तस्य कः अर्थः, उलूकपुच्छम् इव, पुच्छम् अन्तिमः भागः, पुच्छम् इत्युक्ते अत्र सेनायाः अन्तिमः भागः। उलूकपुच्छम् इव पुच्छम् यस्याः सा, तादृशी सेना इति विग्रहवाक्यं। पुनरपि एकवारं वदामि, कीदृशमस्ति, उलूकपुच्छम् इव पुच्छम् यस्याः सा तादृशी सेना, उलूकपुच्छी सेना इति भवति। तत्रापि एवमेवमस्ति। तत्र उलूकपुच्छशब्दः, पुच्छशब्दः तस्मात् पूर्वम् उलूकशब्दः उपमानवाची, तेन कारणेन पक्षशब्दे परे अथवा पुच्छशब्दे परे उपमानवाचकात् नित्यं ङीष् भवति। नित्यं ङीष् भवति चेत् उलूकपक्षी सेना अथवा उलूकपक्षीशाला अथवा उलूकपुच्छी सेना इति नित्यं ङीष् प्रत्ययः भवति इति प्रक्रियां तु भवन्तः जानन्ति। पुच्छशब्दस्य यदा वयं कृतवन्तः तदेव अस्ति इति। एतावत् इदं सूत्रम् अत्र समाप्तं। किञ्चित् दीर्घं सूत्रमस्ति एतत्। नासिकोदरौष्ठजङ्घादन्तकर्णशृङ्गाच्च इति सूत्रं दीर्घं सूत्रमस्ति। तत् सूत्रम् इदानीम् अत्र समाप्तम्। अत्र उक्तद्वित्रिविषयाः सन्ति, तद् अहं किञ्चित् पार्श्वे स्थापितवान् अस्मि। तद् वयं श्वः यदा अग्रिमसूत्रं यदा आगच्छति तस्मिन् सन्दर्भे अहं तस्य विवरणं करिष्यामि इति अत्र वयम् इदानीं तिष्ठामः। श्वः अग्रिमे वर्गे वयं न क्रोडादिबहुवचः इति सूत्रेण सह पुनः आरभामः। शान्तिमन्त्रेण समापयामः। देशसिमरन् कुर्वन्तु। अस्तु। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः।